यज्ञोपवीतं धारयामि उपवस्त्रं सुजातो ज्योतिका सह धर्मपरूतवासरस्व वासो अग्ने विश्वरूपको संवेशविभावसो महागणाधिपतये नमः। उपवस्त्रं धारयामि वस्त्रोपवस्त्रान्ते आत्मनीयं जलं समर्पयामि गन्धं त्वां गन्धर्वा अकनौ स्वामिन्द्र स्वां बृहस्पति त्वामोकधे सोमो राजा विद्वान् गन्धं निलेपयामि अक्षतान् अक्षन्नमि वदन्तः अक्षतान् समर्पयामि पुष्पं च पुष्पमाल्यम् स्वाइव सजित्वरिर्भिरुदाः पारैष्णवाः पुष्पं च पुष्पमाल्यं धारयामि सिन्दूरं सिन्धूरिव प्रात्वने जोगनात् पात् प्रमियाः पतयन्ति जिह्वाः कृतस्य धारा सिन्दूरं समर्पयामि नाना पर्वद्रव्याणि अहिरिबभूगै प्रचेति बाहुञ्जाय हेतिं परिबाधमानः हस्तग्नो विश्वापयुनानि विद्वान् पुमान् पुमाकुसं परिपात् नाना पर्वद्रव्याणि समर्पयामि सुगन्धिद्रव्यम् त्र्यंबकं जजामहे सुगन्धिं पुष्टिवर्धनम् सुगन्धिद्रव्यमपि चिन्तयामि धूपं धूर्पदितं धूर्भजं वयं देवानामसिवन्नितमं प्रप्रीतमं दुष्टतमं देवहूतमं कुर्वान् नैवेद्यं निवेदयामि नैवेद्यं परिपुष्पाणि प्रज्ञप्य प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ऋतुफलानि जाहाबलिनीर्जा अबला अपुवा ऋतुफलानि समर्पयामि ताम्बूलम् यत्पुरुषेणाधिका देवादित्यमत वसन्तो स्यासीदाज्यङ्ग्रीग्म इत्मा सरद्धवि मुखजत्यर्थे लालवङ्गपूगी फलादिताम्बूलं समर्पयामि दक्षिणाद्रव्यम् भूतस्य जातः पतिरेक आसीत सदाधार पृथिवीन्द्यामुदे माङ्कस्मै या विगाप्पिधेम पूर्णफलं पूर्णादर्पि परापद सुपूर्णा यजमानस्य पूजाक्रमस्य शीघ्रातिशीघ्र पूर्णफल प्राप्त्यर्थे अखंड भूगी श्रीफलं समर्पयामि प्रार्थये विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्धिताय नागाननाय स्तुतियाय विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं विगतमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तदा नवमं बालचन्द्रं च गतं दशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि प्रसन्नय्यपणे नरा न च विघ्नभयं तस्य सर्वसिद्धिकरं वरं विद्यार्थी लभते विद्यान् धनार्थी लभते पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्
जपेत् गणपतिस्तोत्रं सर्वैर्मासैः फलं लभेत् संवत्सरेण सिद्धिं जलवतेनात्र संशयः तभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रजा प्रार्थना पूर्वकं नमस्कारान् नमस्करोमि महागणाधिपतये नमः हस्ते जलम् आदाय अनेन पूजनेन श्री महागणपति प्रीयतान् नमः मोदक दुर्वार्चनं करिष्ये।